ततशत्रुञ्जं नाम कुञ्जरं पर्वतोपमं मारुरमः तेजा शुक्रीवप्लवगर्षवः नवनागसहस्राणि ययुरास्ताय वानरा मानुषं विग्रहं कृत्वा सर्वाभरणभूषिता शङ्खशब्दप्रनादैश्च तुन्दुबीनां च निस्वनैः प्रययौ पुरुषव्याघ्रस्तां पुरीं हन्या मालिनीं तत्रुषुस्ते समायान्तं राघवं सबुरशरं विराजमानं बभुषा रथेनादीरतं रता देवर्दयित्वा काकुत्स्थं रामेण प्रतिनन्दितानुजग्मुर्महात्मानं भ्रातृभिः अमात्यैर्ब्राह्मणैश्चैव तदा प्रकृतिभिर्वरुतः श्रिया विरुचे रामो नक्षत्रैरिव चन्द्रमा शपुरोगामिभिस्तूर्यैस्तालस्वस्तिगवाणिभिः प्रव्याहरद्भिर्मुदितैर्मङ्गलानि ययौवृत अक्षतं जातरूपं च गावकन्या तदद्विजा नरामोदगस्ताश्च रामस्य पुरतो ययुः सख्यं च रामशुग्रीवो प्रभावं च अनिलात्मजे वानराणां च तत्कर्म राक्षसानां च तद्बलं विभीषणस्य संयोगम् आशशेषु च मन्त्रिणं श्रुत्वा तु विषम्य जग्मुरयोध्यापुरवासिनः।